महाकालेश्वराय नमः, नीलकण्ठेश्वराय नमः। रावणकृत श्री शिवताण्डव स्तोत्र द्वारा अर्चनम्। ओम जटाटवीगलज्जल प्रवाहपावितस्थले गलेवलं गलम्बितं भुजङ्गतुङ्गमालिकां टमट्टमट्टमट्टमन्निनादमट्टमर्वयं चकानचण्डताण्डवं तनोतु नः शिवः। जटाकटाहसम्भ्रमभ्रमञ्जनं परिधरे विलोलवीचिवल्लरी विराजमानमूर्धने धगद्धगद्धगज्ज्वलट्टपावके किशोरचन्द्रशेखरे रतिप्रदक्षिणं धराधरेन्द्रनन्दने विलासबन्धुबन्धुनात् पुनर्दिगन्तु सन्तति प्रमोदमानमानसे कृपाकटाक्षधोरणे निरुद्धदुर्धरापदि क्वचिद्दिगम्बरे मनो विनोदमेतु वस्तुने जटाभुजङ्गमे उत्तरीयमेदुरे मनो विनोदमद्भुतं विभक्तभूतभर्तने सहस्रलोचन प्रभेदशेखरे कशेखर प्रसूनधूनि धोरणे विधूतराङ्गपीठभो भुजङ्गराजमालयानि बद्धजाटजूट। महाकालेश्वराय नमः, नीलकण्ठेश्वराय नमः। रावणकृत श्री शिवताण्डव स्तोत्र।